शिवशक्त्यायुक्तो यदि भवति शक्तप्रभवितुम् न चेदेवं देवो न खलु कुशलस्पन्दितुमपि अतस्त्वाम् आराध्या हरिहरविरिञ्चादिभिरपि प्रणन्तुम् स्तोतुम् वा कथमकृतपुण्यप्रभवति तनीयां सम्पांसु तव चरणपङ्केरुहभवम् विरिञ्जिसञ्चिन्वन् विरचयति लोकान् विकलम् वहत्येनम् शौरिः कथमपि सहस्रेण शिरसा हरः संक्षुध्यैनम् भजति भसितो धूलनविधिम् अविद्यानाम् अन्तस्तिमिरमिहिरद्वीपनगरी जडानाम् चैतन्यस्तभगमकरन्दसृदिज्झरी दरिद्राणाम् चिन्तामणिगुणनिका जन्मजलधौ निमग्नानाम् दंष्ट्रा मुररिभुवराहस्य भवति वदन्यप्राणिभ्याम् अभयवरदो दैवतगणः त्वमेकानैवासि प्रकटितवराभीत्यभिनया भयात्रातुम् दातुम् फलमपि च वाञ्छासमधिकम् शरण्ये लोकानाम् तव हि चरणावेव निपुणौ हरिस्त्वामाराध्य प्रणतजनसौभाग्यजननी पुरा नारी भूत्वा पुररिपुमभिक्षोभमनयत् स्मरोऽपि त्वाम् नत्वा रतिनयनलेह्येन वपुषा मुनीनामप्यन्तप्रभवतिः मोहाय महता धनुपुष्पं मौर्वी मधुकरमयी पञ्चविशिखाः वसन्तः सामन्तो मलयमरुदायोधनरथः तथापेकः सर्वं हिमगिरिसुते कामपि कृपाम् अपाङ्गात्ते लब्ध्वा जगदिदमनङ्गो विजयते क्वणत्काञ्चीदाम करिकलभकुम्भस्थलनदा परिक्षीणा मध्ये परिणत शरच्चन्द्रवदना धनुर्बाणान् पाशम् श्रीणिमपि दधानात् करतलैः पुरस्तादास्ताम् नः पुरमथितुः आहो पुरुषिका सु
सुधा सिन्धोर्मध्ये सुरविटपि वाटी परिवृते मणिद्वीपे नीपोप वनवति चिन्तामणिगृहे शिवाकारे मञ्चे परमशिवपर्यङ्गनिलया भजन्ति त्वां धन्याः कतिचन चिदानन्दलहरी महिं मूलाधारे कमपि मणिपूरे हुतवहं स्थितं स्वाधिष्ठाने हृदि मरुतमाकाशमुपरि मनोऽपि भ्रूमध्ये सकलमपि भित्त्वा कुलपथम् सहस्रारे पद्मे सहरहसि पत्या विहरसे सुधाधारासारैः चरणयुगलान्तर्विगणितैः प्रपञ्चं सिञ्चन्ति पुनरपि रसाम्नायमहसः अवाप्य स्वां भूमिं भुजगनिभम् अद्युष्टवलयम् स्वमात्मानं कृत्वा स्वपिशिकुलकुण्डे कुहरिणी चतुर्भिः श्रीकण्ठैः शिवयुवतिभिः पञ्चभिरपि प्रभिन्नाभिः शम्भोः नवभिरविमूलप्रकृतिभिः चतुश्चत्वारिंशत् वसुदलकलाश्रत्रिवलयत्रिरेखाभिः सार्धं तव चरणकोणाः परिणता त्वदीयं सौन्दर्यं तु हिनगिरिकल्मे तुलयितुं कवीन्द्राः कल्पन्ते कथमपि विरिञ्चि प्रभृतयः यदा लोकौत्सुक्यात् अमरललनायान्ति मनसा तपोभिः दुष्प्रापामपि गिरिशसायुज्य पदवी नरं वर्षीयांसं नयनविरसं नर्मसुजडं तवापाङ्गालोके पतितं अनुधावन्ति शतशः गडद्वेणीबन्धाः कुचकलशविस्रस्तसिचया हठाद्दृढ्यत्काञ्चः विगणितदुकूला युवतयः क्षितौ षट्पञ्चाशद्विसमधिक पञ्चाशदुदके हुदाशे द्वाषष्टिकि चतुरधिक पञ्चाशदनिले दिवि द्विषट्त्रिंशत् मनसि च चतुष्षष्टिरिति ये मयूखाः तेषामप्युपरि तव पादाम्बुजयुगम् शरज्जोत्स्नाशुद्ध
Yes, we had to mend that time. Oh. In 95 block, we did it for a week, this one. This is our regular thing. Yeah, I wonder if you can... I can't order it, no? Huh? If you find them for me? You are on my... ॐ नमो भगवते रुद्राय ॐ नमस्ते रुद्रमन्यव उतो दहिषवे नमः नमस्ते अस्तु धन्वने बाहुभ्यामुतते नमः या दहिषु शिवतमा शिवं बभूव ते धनुः शिवाश रम्या जातपतजा नो रुद्रमृडजा याते रुद्र शिवा तनूर घोरा पापकाशिनी दयानस्तनु वाचन्तमजा गिरिशन्ताभिचाकशीः याविशुं गिरिशन्तहस्ते बिभर्ष्यस्तवे शिवाङ्गिरित्रताङ्कुरुमाहिकं सेः पुरुषं जगते शिवे नमचसा त्वा गिरिशाच्छावदामसि यथा नः सर्वविज्जगदजक्ष्मकुं सुमदा असत् अध्यमोचदधिभक्ता प्रथमो दैव्योऽभिषक् अहीकश्च सर्वाञ्जम्भजन् सर्वाश्च जातु धान्यः असौ यस्ताम्रो अरुण उत बभ्रुः सुमङ्गलः ये जैवागुं रुद्रा अधितो दिक्षुश्रिता सहस्रचो वैठागुं हेड ईमहे असंयो वसत्पतिनीलग्रीवो विलोहितः उतैनं गोपा अदृशं न दृशं मुदहार्यः उतैनं विश्वा भूतानि सदृष्टो मृडजातिनः नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीडुषे अथोजे अस्य सत्त्वानो हन्तेभ्यो करं नमः प्रमुञ्च धन्वनस्त्वमुभयोरार्तिजोज्याम् याश्च ते हस्त इषवः पदाता भगवोमप अवतत्यधनुस्त्वकं सहस्राक्षशते सुधे निषेद्य शल्यानां मुख शिवो नः सुमना भव विद्यं धनुः कपत्तिनो विशल्यो बाणपाकम् उत अनेशन्नस्येषव आपुनस्य निशं गतिः याते हेतिं मीढुष्टमहस्ते बभूवते धनुः तजास्मानि विश्वतस्त्वमयक्ष्मजा परिभुज नमस्ते अस्त्वायुधाजानाततय विष्णवे उभाभ्यामुदते नमो बाहुभ्यान्तपधन्वने परिते धन्वनो हेति नस्मान् मृणक्तु विश्वतः अथो य इषुधिस्तवारे अस्मन्निधे हितम् शम्भवे नमः
नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः नमो हिरण्यवाहवे सेनान्ये दिशां च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः सस्पिञ्जराय त्रिषीमते पथीनां पतये नमो नमो वपृषाय विव्याधिनेन्नानां पतये नमो नमो हरिकेशायोपभीतिने पुष्टानां पतये नमो नमो भवस्य हेत्यै जगतां पतये नमो नमो रुद्राजातताभिने क्षेत्राणां पतये नमो नमः सूताय हन्त्याय वनानां पतये नमो नमो रोहिताय स्थपतये वृक्षाणां पतये नमो नमो मन्त्रिणे वाणिजाय कक्षाणां पतये नमो नमो भुवन्तरे वारिवस्कृतायौषधीनां पतये नमो नम उच्चैर्घोषाय क्रन्दयते पत्तीनां पतये नमो नमः कृत्स्रभीताय धापते सत्वनां पतये नमः नमः सहमानाय निव्याधिन आव्याधिनीनां पतये नमो नमः ककुभाय निषङ्गिणे स्तेनानां पतये नमो नमो निषङ्गिण निषुधिपते तस्कराणां पतये नमो नमो वञ्चते परिवञ्चते स्तारूणां पतये नमो नमो निचेदवे परिचरायारण्यानां पतये नमो नमः सृकाविभ्यो जिघागुं सद्भ्यो उष्णतां पतये नमो नमो शिवद्भ्यो नक्तञ्चरद्भ्यः प्रकृन्तानां पतये नमो नम उष्णीषिणे गिरिचराय कुलुञ्चानां पतये नमो नम इषुवद्भ्यो धन्वाविभ्यश्च भो नमो नम आदन्वानेभ्यः प्रतिदधारे भ्यश्च भो नमो नम आयच्छद्भ्यो विसृजद्भ्यश्च भो नमो नमोऽस्यद्भ्यो विध्यद्भ्यश्च भो नमो नम आसीनेभ्यश्च जानेभ्यश्च भो नमो नम स्वपद्भ्यो जाग्रद्भ्यश्च भो नमो नमस्तिष्ठद्भ्यो धावद्भ्यश्च भो नमो नमः सभाभ्यः सभापतिभ्यश्च भो नमो नमो अश्वेभ्योऽश्वपतिभ्यश्च भो नमः नम आव्याधिनेभ्यो विभिध्यन्तेभ्यश्च भो नमो नम उगणाभ्यस्तृगंहतेभ्यश्च भो नमो नमो गृत्सेभ्यो गृत्सपतिभ्यश्च भो नमो नमो प्रातेभ्यो व्रातपतिभ्यश्च भो नमो नमो गणेभ्यो गणपतिभ्यश्च भो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च भो नमो नमो महद्भ्यः क्षुल्लकेभ्यश्च भो नमो नमो रसिभ्यो रथेभ्यश्च भो नमो नमो रथेभ्यो रथपतिभ्यश्च भो नमो नमः सेनाभ्यः सेनानिभ्यश्च भो नमो नमः क्षत्रुभ्यः सङ्ग्रहीतृभ्यश्च भो नमो नमस्तक्षभ्यो रथकारे च भो नमो नमः कुलालेभ्यः कम्मारेभ्यश्च भो नमो नमः पुञ्जिष्टेभ्यो निषादेभ्यश्च भो नमो नम इषुकृद्भ्यो धन्वकृद्भ्यश्च भो नमो नमो मृगयुभ्यश्वनिभ्यश्च भो नमो नमश्वभ्यश्वपतिभ्यश्च भो नमः
नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कपर्दिने च व्युक्तकेशाय च नमः सहस्राक्षाय च शतदन्वने च नमो गिरिशाय च शिपिविष्टाय च नमो मीनुष्टमाय च शुमते च नमो ह्रस्वाय च वामनाय च नमो बृहते च वर्षीजसे च नमो वृद्धाय च संवृद्धने च नमो अग्र्याय च प्रथमाय च नम आशवे च जिदाय च नम शीघ्रियाय च शीभ्याय च नम ऊर्म्याय च वस्वन्याय च नम स्रोतस्याय च प्रीत्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च प्रगल्भाय च नमो जघन्याय च बुद्धिजाय च नमः सौभ्याय च प्रतिसर्याय च नमो याम्याय च क्षेम्याय च नम उर्वर्याय च खल्याय च नमश्चोद्याय च वसान्याय च नमो वन्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नम आशुषेणाय चाशुरथाय च नमः शूराय च वभिन्नते च नमो वर्मिणे च वरुधिने च नमो बिल्विने च कवचिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हनन्याय च नमो धृष्णवे च प्रवृषाय च नमो दूताय च प्रहिताय च नमो निषङ्गिणे चेषु धिमते च नमस्तीक्ष्णे च वेचायुधिने च नमस्वायुधाय च सुधन्वने च नमः श्रुत्याय च पथ्याय च नमः काट्याय च नीत्याय च नमः सूद्याय च सरस्याय च नमो नार्याय च वैषन्ताय च नमः कोप्याय च वट्याय च नमो वर्ष्याय च वर्ष्याय च नमो मेघ्याय च विद्युत्याय च नम ईद्रिजाय च तप्याय च नमो वात्याय च रेश्म्याय च नमो वास्तव्याय च वास्तुपाय च नमः सोमाय च रुद्राय च नमस्ताम्राय च रुणाय च नमः शङ्गाय च पशुपतये च नम उग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो हन्द्रे च हनीषसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमस्तीर्थ्याय च कूल्याय च नमः पार्याय च भार्याय च नमः प्रतरणाय चोत्तरणाय च नम आतार्याय च लाद्याय च नमः शष्ट्याय च फेन्याय च नमः सिकत्याय च प्रवाह्याय च नम इरिण्याय च प्रपथ्याय च नमः इगुंशिलाय च क्षगणाय च नमः कपर्दिने च पुलस्तये च नमो गोष्ठ्याय च गृह्याय च नमस्तल्प्याय च गेह्याय च नमः कात्याय च गह्वरेष्ठाय च नमो सदय्याय च निवेष्ट्याय च नमः पागुंसव्याय च रजस्याय च नमः शुष्क्याय च हरित्याय च नमो लोप्याय च लप्याय च नम ऊर्व्याय च सूर्म्याय च नमः पर्ण्याय च पर्णशत्याय च नमोपगुणमाणाय च भिघ्नते च नम अक्षिदते च प्रक्षिदते च नमो वह्किरिकेभ्यो देवानागं हृदयेभ्यो नमो विक्षीणकेभ्यो नमो विचिन्वत्केभ्यो नम आनिर्हतेभ्यो नम आमीवत्केभ्यो
अंधसस्पते दरिद्रं नीललोहित केशां पुरुषाणामेषां पशूनां माधेर्मारोमो एषां किञ्चन ममत् याते रुद्र शिवा तनु शिवा विश्वाह भेषजी शिवा रुद्रस्य भेषजी तगानो मृडजीवसे इवागुं रुद्राग तपसे कपत्तिने क्षगत्वीराज प्रभरा महेवतिं यथा नश्यमसद्विपदे चतुष्पदे विश्वं पुष्टं ग्रामे अस्मिन्ननातुरम् मृडानो रुद्रोत नो वयस्कृधि क्षगद्वीराजनमसा विधेमते यच्छं जजोश्च मनुरागजे पिता तदश्यामतमरुद्रप्रणीतौ मानो महान्तमुतमानो अर्भकं मान उक्षन्तमुतमान उक्षितम् मानो वधेस्पितरं मोत मातरं प्रियामानस्तनुवो रुद्ररीरिषः मानस्तोकेतनजे मान आयुषि मानो गोषु मानो अश्वेषुरीरिषः वीरान्मानो रुद्रभामितो वधीर्हविष्मन्तो नमसा विधेमते आरात्ते गोघ्न उत पूरुषघ्ने क्षगद्वीराय सुन्नमस्मेते अस्तु रक्षाचनो अधि च देव ब्रूह्यथा च नश्चम्म गच्छद्विबर्हाः सुहिश्रुतं गर्तसदं युवानं मृगन्न भीममुपहत्वमुग्रम् मृडाचरित्रे रुद्रस्तवानो अन्यन्ते अस्मन्निपपन्तु सेनाः परिडो रुद्रस्य हेतुर्मृडक्तु परित्वेषस्य दुर्मतिरघायोः अवस्थित भगवद्भ्यस्तनुष्वमीभस्तोकाजतनजाय मृडज मीढुष्टव शिव तव शिवो नः सुमना भव परमे वृक्ष आयुधं निधा च कृत्तिं वसा न आचर पिनाकं विद्धदागहि विगिरिद विलोहित नमस्ते अस्तु भगवः यास्ते सहस्रगुं हेतजोऽन्यमस्मन्निपपन्तु ताः सहस्राणि सहस्रधा बाहुवोस्तव हेतजः तासामीशानो भगवः पराचीना मुखाकृधि सहस्राणि सहस्रशोजे रुद्रा अधिभूम्याम् तेषाकं सहस्रयो जने बधन्नानि तन्मसि अस्मिन् महत्यर्डपेऽन्तरिक्षे भव अधि नीलग्रीवाश्रितिकण्ठाः शर्वा अधः क्षमाचराः नीलग्रीवाश्रितिकण्ठादिवगुं रुद्रा उपश्रिताः ये वृक्षेषु सस्पिञ्जरा नीलग्रीवा विलोहिताः ये भूतानामधिपतयो विशिखा सः कपर्दिनः ये अन्येषु विविध्यन्ति पात्रेषु पिबतो जनान् ये पथां पथि रक्षज ऐलभृता यव्युधः ये तीर्थानि प्रजरन्ति सृगावन्दो निषङ्गिणः य एतावन्तश्च भूजागुंसश्च दिशो रुद्रामितस्थिरे तेषाकं सहस्रयो जने वधन्वानि तन्मसि नमो रुद्रेभ्यो ये पृथिव्यायेन्दरिक्षे ये दिविजे शामन्नं वातो वर्षमिष वस्तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रदीचीर्दशोदीचीर्दशोर्ध्वास्तेभ्यो नमस्ते नो मृडयन्तु ते यन् विष्मो यश्च नो द्वेष्टितं भोजं भेदधामि त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम्
उर्वारुकमिव बन्धनान् मृत्योर्मुक्षे जवामृतात् यो रुद्रो अग्नौ यो अप्सुज ओषधेषु यो रुद्रो विश्वा भुवना विवेश तस्मै रुद्राय नमो अस्तु तमुष्टु हिजस्विषुः सुधन्वाजो विश्वस्य क्षगति भेषजस्य यक्ष्मा महे सौ मनसा च रुद्रन्नमो भिर्देवमसुरन्दुवस्य अयम् मे हस्तो भगवान् अयम् मे भगवत्तरः अयम् मे विश्वभेषजोऽयम् शिवाभिमर्शनः एते सहस्रमयुधम् वाचा मृत्यो मत्याय हन्तवे तानि यज्ञस्य वाजजा सर्वानवजजामहे मृत्यवे स्वाहा मृत्यवे स्वाहा ॐ नमो भगवते रुद्राय विष्णवे मृत्युर्मे पाहि प्राणानां ग्रन्थिरसि रुद्रो मा विशान्तकः तेनान्नेनाप्याजस्व सदा शिवो ॐ शान्ति शान्ति शान्तिः उदाकरातमोदकं सदा विमुक्तिसाधकं कलादरावतंशकं
विलासि लोकरक्षकम् मुदाकरतमोदकम् सदा विमुक्तिसाधकम् कलाधरावतम् शकम् विलासि लोकरक्षकम् अनायकैकनायकम् विनाशितेव दैत्यकम् नताशुभाशुनाशकम् नमामितम् विनायकम् नतेतरादिभीकरम् नवोदिता कवास्वरम् नमत्सुरारिनिर्जरम् नदादिकापदुर्धरम् सुरेश्वरम् निधीश्वरम् गजेश्वरम् गणेश्वरम् महेश्वरम् तमाश्रये परात्परम् निरन्तरम् समस्तलोकशङ्करम् निरस्त्य दैत्यकुञ्जरम् धरे धरोदरम् वरम् वरेव भक्तमक्षरम् कृपाकरम् क्षमाकरम् मुदाकरम् यशस्करम् नमस्करम् नमस्कृतम् नमस्करोमि भास्वरम् अकिञ्चनार्तिमार्जनम् चिरन्तनोक्तिभाजनम् पुरारिपूर्वनन्दनम् सुरारिगर्वशर्वणम् प्रपञ्चनाशभीषणम् धनञ्जयादिभूषणम् कपोलदानवारणम् भजे पुराणवारणम् नितान्तकान्तदन्तकान्तिमन्तकान्तकात्मजम् अचिन्त्यरूपमन्तहीनमन्तराय कृन्तनम् हृदन्तरे निरन्तरम् वसन्तमेव योगिनाम् तमेकदन्तमेव तम् विचिन्तयामि सन्ततम् महागणेश पञ्चरत्न आर्धरेण योऽन्वहम् प्रजल्पति प्रभातकेरदस्मरणगणेश्वरम् अरोगताम् दोषताम् शुशाहितिम् सुपुत्रताम् समायुधायुरष्ट्रभूतिम् अभ्युपैति सोचिर ब्रह्म मुरारिसुरार्चितलिङ्गम् निर्मलभाषितशोभितलिङ्गम् जन्मजदुःखविनाशकलिङ्गम् तत्प्रणमामि सदाशिवलिङ्गम् देवमुनिप्रवरार्चितलिङ्गम् कामदहम् करुणाकरलिङ्गम् रावणदर्पविनाशनलिङ्गम् तत्प्रणमामि सदाशिवलिङ्गम् सर्वसुगन्धिसुलेपितलिङ्गम् बुद्धिविवर्धनकारणलिङ्गम् सिद्धसुरासुरवन्दितलिङ्गम् तत्प्रणमामि सदाशिवलिङ्गम् कनकमहामणिभूषितलिङ्गम् पणिपतिवेष्टितशोभितलिङ्गम् दक्षसुयज्ञविनाशनलिङ्गम् तत्प्रणमामि सदाशिवलिङ्गम् कुङ्कुमचन्दनलेपितलिङ्गम् पङ्कजहारशुशोभितलिङ्गम् सञ्चितपापविनाशनलिङ्गम् तत्प्रणमामि सदाशिवलिङ्गम्
देवगणार्जित सेवित लिंगम भावेर्भक्ति विरेव च लिंगम दिनकर कोटि प्रभाकर लिंगम तत्प्रणमामि सदा शिवलिंगम अष्टदलोपरिवेष्टित लिंगम सर्वसमोद्भव कारण लिंगम अष्टदरिद्र विनाशन लिंगम तत्प्रणमामि सदा शिवलिंगम सुरगुरु सुरवर पूजित लिंगम सुरवण पुष्प सदार्जित लिंगम परात्परं परमात्मक लिंगम तत्प्रणमामि सदा शिवलिंगम लिंगाष्टकम् इदं पुण्यं यत् पटे शिवसन्निधौ शिवलोक ववाप्नोति शिवेन सह मोदते। नागेन्द्रहाराय त्रिलोचनाय भस्मांगरागाय महेश्वराय नित्याय शुद्धाय दिगंबराय तस्मै नकाराय नमः शिवाय मंदाकिनी सलिल चंदन चर्चिताय नंदीश्वर प्रमथनाथ महेश्वराय मंदार पुष्प बहु पुष्प सुपूजिताय तस्मै मकाराय नमः शिवाय शिवाय गौरी वदनार वृंदाय सूर्याय दक्षत्वरनाशकाय श्रीनीलकंठाय वृषध्वजाय तस्मै शिकाराय नमः शिवाय वसिष्ठ कुंभोद्भव गौतमाय मुनींद्र देवार्चित शेखराय चंद्राक वैश्राण लोचनाय तस्मै वकाराय नमः शिवाय यक्षस्वरूपाय जटादराय पिनाकहस्ताय सनातनाय दिव्याय देहाय दिगंबराय तस्मै यकाराय नमः शिवाय पंचाक्षरम् इदं पुण्यं यः पठे शिवसन्निधौ शिवलोक ववाप्नोति शिवेन सह मोदते।
Hara Om
देवराज्य सेव्यमान पापनाग्रि पंकजं ज्ञालयज्ञ सूत्रमिन्दुशेखरं कृपाकरं नारदादि योगी वृंद्य वंदितं दिगंबरं काशिकापुरादिनाथ काल भैरवं भजे। काशिकापुरादिनाथ काल भैरवं भजे। ज्वालकोटिबास्वरं भवाब्दितारकं परं नीलकंठमिस्फीतार्थदायकं त्रिलोचनं कालकालमम्बुजाक्षमक्षशूलमक्षरं काशिकापुरादिनाथ काल भैरवं भजे। काशिकापुरादिनाथ काल भैरवं भजे। शूलटङ्कपाशदण्डपादिमादिकारणं श्यामकायमादिदेवमक्षरं निरामयं भीमविक्रमं प्रभु विचित्रताण्डवप्रियं काशिकापुरादिनाथ काल भैरवं भजे। काशिकापुरादिनाथ काल भैरवं भजे। भुक्तिमुक्तिदायकं प्रशस्तचारुविग्रहं भक्तवत्सलं स्थितं समस्तलोकविग्रहं निक्वणन्मनोज्ञहेम किङ्किणीलसस्कटिं काशिकापुरादिनाथ काल भैरवं भजे। काशिकापुरादिनाथ काल भैरवं भजे। धर्मसेतुपालकं त्वधर्ममार्गनाशकं कर्मपाशमोचकं सुशर्मदायकं विभुं स्वर्णवर्णशेषपाशशोभिताङ्गनिर्मलं काशिकापुरादिनाथ काल भैरवं भजे। काशिकापुरादिनाथ काल भैरवं भजे। रत्नपादुकाभिप्रभाभिरामपादयुग्मकं नित्यं अद्वितीयमिष्टदैवतं निरञ्जनं मृत्युदर्पनाशनं करालद्रष्टभूषणं काशिकापुरादिनाथ काल भैरवं भजे। काशिकापुरादिनाथ काल भैरवं भजे। अट्टहासभिन्नपद्मजाण्डकोशसन्ततिं दृष्टिपातनष्टपापजालमुग्रशासनं अष्टसिद्धिदायकं कपालमालिकादरं काशिकापुरादिनाथ काल भैरवं भजे।
काशिकापुरादिनाथ कालभैरवं भजे। भूतसङ्गनायकं विशालकीर्तिदायकं काशीवासलोकपुण्यपापशोधकं विभुं नीतिमार्गकोविदं पुरातनं जगत्पतिं काशिकापुरादिनाथ कालभैरवं भजे। काशिकापुरादिनाथ कालभैरवं भजे। कालभैरवाष्टकं पठन्ति ये मनोहरं ज्ञानमुक्तिसाधनं विचित्रपुण्यवर्धनं शोकमादिदैन्यलोभकोपतापनाशनं ते प्रयन्ति कालभैरवाङ्घ्रिसनिनरातृवम्। काशिकापुरादिनाथ कालभैरवं भजे। काशिकापुरादिनाथ कालभैरवं भजे। Oh,
Om Namah Shivaya. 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 Om Nam
Thank you.
But he should move around. That's important. Kundo sara movement the night. Smooth, nice haircut over here. I will move from inside. I'll take another dhoti so that I can press it and bring it. Did you talk to Pandit? Yes. To our Pandit? Yeah, why? No. when there's a maybe July, maybe. It's paper to write it. I told you, right? It's been approved. Yeah. Approved. Approved. Submit sabhi ho gaya. They have not asked for any questions. Yeah. I know if he comes July, August, September, whatever time, we can go to, he can go and come back. But flights stick challenge now. So. पता नहीं ये कितना कब तक की पूरा clear नहीं होगा ना? August. मैं बच्चों को लेके नहीं जाऊँगा, मैं risk नहीं लूँगा. Yeah, listen, आप अकेले आए, यार इतने वो for 10 days to come, That's what I was thinking. We will see and ask his friend, whoever he could really, the one who can, so if he can, and he will, but you know,
I have to go, I will try in my best. One man, you go on a Tuesday and come back. I will gone for 5 days, I know you can't. Yeah. You go for 10 days or 15 days.